नमो नमः। लौकिकन्यायप्रकरणे अग्रे गच्छामः। प्रत्येकमपि मनुष्यः प्रत्येकं कार्यार्थं कस्यचित् अपेक्षते। तद् साहाय्यं सर्वमपि कार्यं साधयति इति वयं पश्यामः। वयमपि अस्माकं कार्यार्थं कस्यचित् साहाय्यं स्वीकुर्वन्तः एव भवामः। समाजस्य सः नियमः इति चिन्तयतु। एतद् यत् साहाय्यं वयं स्वीकुर्मः तस्य साहाय्यस्य निमित्तं कस्मिन् जने कस्यां व्यक्तौ कः गुणः अस्ति तस्य गुणस्य केवलम् अवलोकनं कृत्वा वयं तस्मात् तत् साहाय्यं स्वीकुर्मः। सोऽपि जनः अस्मासु ये गुणाः विद्यन्ते तेषां गुणानाम् अवलोकनं कृत्वा अस्मदपि साहाय्यम् अपेक्षते। एवं परस्परसाहाय्येन बहूनि कार्याणि वयं सर्वदापि साधयन्तः भवामः। तादृशमेव प्रसङ्गम् एषः न्यायः अन्धपङ्गुन्यायः इति बोधयति। अन्धः इत्यस्य अर्थः नेत्रहीनः यः द्रष्टुं न शक्नोति। पङ्गुः यः खञ्जः अस्ति इति वा यस्य एकः पादः नास्ति इति वा सः चलितुं न शक्नोति इति तादृशी स्थितिः यस्य भवति पङ्गुः इति कथ्यते। अन्धः चलितुं शक्नोति, पङ्गुः द्रष्टुं शक्नोति। अतः तस्य अवगुणः कः, न्यूनता का इति त्यजामः चेदपि तत्र ये गुणाः सन्ति तेषां गुणानामेव यदि आदानम् अस्माभिः क्रियते, स्वीकरणं क्रियते, तर्हि सः अन्धः चेदपि पङ्गुः चेदपि उपयोगी भवति इति वयमपि अवगन्तुं शक्नुमः। प्रसङ्गः एवमेव घटितः क्वचित्। कश्चन अन्धः आसीत्, अपरः कश्चन पङ्गुः आसीत्। पङ्गुः अन्धः द्वौ अपि क्वचित् कुत्रचित् गन्तुम् इच्छतः। पङ्गुः चलितुं न शक्नोति इति न चिन्तयति, अन्धः द्रष्टुं शक्नोति इत्यपि न चिन्तयति। द्वौ परस्परं मिलतः, परस्परं साहाय्यं कुरुतः। पङ्गुः वदति चिन्तां न करोतु, अहं मार्गं वदामि कुत्र गन्तव्यम् इति। अन्धः वदति भवान् चिन्तां न करोतु, भवान् मम स्कन्धयोः उपविशतु, अहं भवन्तं नयामि। यः पङ्गुः अस्ति सः अन्धस्य नेत्ररूपेण कार्यं करोति, यः अन्धः अस्ति सः पङ्गोः पदरूपेण कार्यं करोति। आहत्य परस्परगुणस्य आदानेन स्वीकरणेन उपयोगेन च द्वौ अपि गन्तव्यस्थानं प्राप्नुतः। एवं क्रमेण अन्धपङ्गुन्यायस्य उपयोगः तत्र भवति, वयम् अस्माकं पुस्तके एकदा पठामः चेत् ज्ञायते अंतिमं वाक्यम्, अतः इस न्याय को वही उद्धृत किया जाता है जहाँ परस्पर सहयोग एक दूसरे के गुणों को ध्यान में रखते हुए कार्य सिद्ध किया जाता है। संस्कृतस्य अध्ययन समये अपि अस्माभिः एकः गुणः इतः स्वीकरणीयः, तन्नाम गुणाधानम्। यस्मिन् यः गुणः अस्ति तस्य उपयोगः करणीयः, परस्पर सहभागः करणीयः, सहयोगः करणीयः, अनन्तरं कार्यं साधनीयम् इति एतस्य न्यायस्य द्वारा वयम् अवगन्तुं शक्नुमः। अपरः अत्यन्तं उत्कृष्टः प्रसिद्धः न्यायः अस्ति, अस्माकं कृते आनन्ददायी अपि अस्ति। वृद्धकुमारी वाक्यन्यायः इति तस्य नाम। विचित्रा घटना अस्ति, किन्तु बुद्धिः कथं प्रयोक्तव्या इत्यस्यपि उत्तमम् उदाहरणम् इति वयं वक्तुं शक्नुमः। प्रसङ्गः एवमस्ति, काचित् वृद्धा आसीत्। सा बहु तपस्यां करोति, साधनां करोति। देवेन्द्रः, देवानां राजा इन्द्रः प्रसन्नः भवति। यदा प्रसन्नः भवति तदा तां वृद्धां पृच्छति, वदतु किम् अपेक्षितम्, अहं प्रसन्नः अस्मि, वरदानं ददामि इति। तदा सा वृद्धा एकं वाक्यं वदति, वृद्धकुमारी वाक्यम् इति यदा अस्ति तद् वदामः। किं वाक्यं वदति?
केवलम् एकं वरदानं ददातु यत् मम पुत्राः सुवर्णस्थालिकायां प्रचुरमात्रया घृतं दधि दुग्धम इत्यादि भोजनं कुर्वन्तः सन्ति इति अहं द्रष्टुम् इच्छामि। इस प्रसंग में जब वो देवेंद्र जी प्रसन्न हो जाते हैं, देवाधिदेव प्रसन्न हो जाते हैं, तो वे उसे कहते हैं कि चलिए आप अभी वर मांगिए। तो ये कहते हैं मैं ऐसा वर चाहती हूँ कि मेरे बेटे सोने की थाली में घी दूध दही वगैरह प्रचुर मात्रा में अधिक प्रमाण में आनंद से खा रहे हैं। भले ही एक वाक्य है, लेकिन इस एक वाक्य से उस वृद्ध महिला ने क्या क्या प्राप्त किया। उसे अगर पुत्र होने हैं तो स्वाभाविक है उसका विवाह होना चाहिए। विवाह होने के लिए वो युवती होनी चाहिए, इसीलिए पहले वो युवती हो ऐसा एक वर उसने मांगा। कहा नहीं प्रत्यक्ष, लेकिन वो वर मांगा। फिर मेरा विवाह हो, फिर मुझे बच्चे हो, और इतना ही नहीं तो मेरी अच्छी संपत्ति भी हो कि मेरे बच्चे घी दूध दही ये सारे पदार्थ सोने की थाली में खा सके। इतनी समृद्धि, इतना वैभव, इतने पैसे, इतना धन, इतनी संपत्ति, वो सब कुछ मुझे प्राप्त हो। ये सारी चीज़ें उस वृद्ध महिला ने केवल एक वाक्य से मांग ली, तो वो वृद्धा कुमारी हो गई और उसका वाक्य उसे कई सारी चीज़ें दे गया। वृद्ध कुमारी वाक्य न्याय से यह अभिप्राय है कि जब हम किसी छोटे से एक वाक्य से और या तो छोटी सी क्रिया से बहुत कुछ साध्य कर लेते हैं, उस प्रसंग में इस न्याय का हम उपयोग कर सकते हैं।